जय श्रीमन्नारायण फस्ट तेलुगु अंड देन इंग्लीश वाल्मीकि रामायण बालकांड याबाई एडव सर्ग विश्वामित्रुडु तपस्सु चेसी राजर्षि अवुतुन्नटुवंटि विषयानि इंदुलो चेप्तू उन्नारु इन वाल्मीकि रामायण बालकांड 57th सर्ग विश्वामित्र has done tapasya and became rajarshi. He moved from raju to rajarshi, king to rajarshi. That is what is explained in this chapter. Om asmadgurubhyo namaha. Om Sri Raghunandana Parabrahmane namaha. अधा श्रीमद्रामायणे बालकाण्डे सप्तपञ्चाशः सर्गः आपदामुपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं धर्मात्मा सत्यसन्धश्च रामो दासरथिर् यदि पौरुषे च प्रतिद्वन्द्वः शरैनं जहिरावनिम् ततः संतप्त हृदयः स्मरण निग्रहमात्मनः विनिस्वस्य विनिस्वस्य कृतवैरो महात्मनः ततः संतप्त हृदयः स्मरण निग्रहमात्मनः विनिस्वस्य विनिस्वस्य कृतवैरो महात्मनः सदक्षिणां विसंगत्वा महिष्या सह राघव तताप परमं घोरं विश्वामित्रो महत्तपः अधास्य जज्ञिरे पुत्राः सत्यधर्मपरायणाः हविष्यन्दो मधुष्यन्दो दृढनेत्रो महारथः पूर्णे वर्षशास्त्रे तो ब्रह्मा लोकपितामह अब्रवीन मधुरं वाक्यं विश्वामित्रं तपोधनं जिता राजर्षि लोकास्ते तपसा कुशिकात्मजा अनेन तपसा त्वां तु राजर्षिरिति विद्महे एवमुक्त्वा महातेजा जगाम सह दैवतैः त्रिविष्टपं ब्रह्मलोकं लोकानां परमेश्वरः विश्वामित्रोऽपि तच्छ्रुत्वा हया किञ्चित् अवाङ्मुखः दुःखेन महताविष्टः समन्यरिदम् अब्रवीत् तपश्चस् महत्तप्तं राजर्षिरिति मां विदुः देवास्सर्षिगणाः सर्वे नास्ति मन्ये तपः फलम् इति निश्चित्य मनसा भूय एव महातपाः तपश्चकार काकुत्सा परमं परमात्मवान् एतस्मिन्नेव काले तु सत्यवादी जितेन्द्रियः त्रिशङ्कुरिति विख्यात इक्ष्वाकुकुलवर्धनः तस्य बुद्धिसमुत्पन्ना यजेयमिति राघवान् गच्छेयं स शरीरेण देवानां परमां गतिं सवशिष्टं समाहूय कथयामास चिन्तितम् अशक्यमिति चाप्युक्तो वसिष्ठेन महात्मना सुप्तिवा प्रत्याख्यातो वसिष्ठेन स ययौ दक्षिणां दिशं ततस्तत्कर्म सिद्ध्यर्थं पुत्रांस्तस्य गतो नृपः वासिष्ठा दीर्घतपसस्तपो यत्र हि ते पिरे त्रिशङ्कुः सुमहातेजाः शतं परमभास्वरम् वसिष्ठपुत्रान् तदृशे तप्यमानान् यशस्विनः सोऽभिगम्य महात्मानः सर्वानेव गुरोस्सुतान् अभिवाद्यानुपूर्व्येन ह्रिया किञ्चिदवाङ्मुखः अब्रवीत् सुमहाभागान् सर्वानेव कृताञ्जलिः शरणं वः प्रपद्येऽहं शरण्यान् शरणागतः ख्यातोऽस्मि भद्रं वो वसिष्ठेन महात्मना इष्टुकामो महायज्ञं तदनुज्ञातुमर्हथ गुरुपुत्रासहं गुरुपुत्राणहं सर्वान् नमस्कृत्य प्रसादये शिरसा प्रणतो याचे ब्राह्मणां तपसिस्थितान् ते मां भवन्तः सिद्ध्यर्थं याजयन्तु समाहिताः सशरीरो यदाहं किं देवलोकमवाप्नुयां प्रत्याख्यातो वसिष्ठेन गतिमन्यां तपोधनाः गुरुपुत्रानृते सर्वानाहं पश्यामि काञ्चन इक्ष्वाकूणां हि सर्वेषां पुरोधाः परमा गतिः पुरोधसस्तु विद्वांसस्तारयन्ति सदा नृपान् तस्मादनन्तरं सर्वे भवन्तो दैवतं मम पुरोधसस्तु विद्वांसः तारयन्ति सदा नृपान् तस्मादनन्तरं सर्वे भवन्तो दैवतं मम इत्यार्षे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये बालकाण्डे सप्तपञ्चाशः सर्गः आपदामुपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्
धर्मात्मा सत्यसंधश्च रामो दाशरथिर्यदि पौरुषे च प्रतिद्वन्द्वः शरैनं जहिरावणिम्। ओम श्री रघुनंदन परब्रह्मणे नमः। ओम अस्मद्गुरुभ्यो नमः। जय श्रीमन्नारायण।